गुरुभ्यो नमः। सर्वेभ्यः स्वागतम्। पूर्वस्यां कक्षायाम् अस्माभिः कतिपय अत्र अस्मिन् पाठ्यक्रमे के विषयाः चर्चयिष्यन्ते इति प्रथमं विलोक्य तदूर्ध्वं पद्यशब्दार्थः कः, किं नाम छन्दः, पद्यं काव्यं चेत्यनयोः को वा भेदः, एते केचन अंशाः अस्माभिर्विलोकिताः। तदनु गुरुलघुप्रस्तारौ अस्माभिर्दृष्टौ, तथा च वृत्तभेदाः अपि मया संक्षेपेण कथिताः। उत्तरत्र अहं तस्य विवरणं करिष्यामि यदा अर्धसमवृत्तानि परिचायन्ते तदा तद्भेदाः स्फुटमस्माभिरवगम्यन्ते। तथा च इदमपि अस्माभिर्विलोकितं यत् बहूनां भवताम् एते विषयाः ज्ञाताः स्युः, तथापि सामग्र्यं भवतु इति दृष्ट्या कोऽपि विषयः प्राथमिकः अत्र लुप्तो मा भूत् इति दृष्ट्या मया एतेऽपि अंशाः अत्र निगदिताः सन्ति। अष्टौ गणाः एतद्दृष्ट्या तन्नाम छन्दो छन्दो लक्षणानि कथयितुं तद्दृष्ट्या एते अष्टौ गणाः उल्लिखिताः वर्तन्ते। तथा च एतेषां लक्षणान्यपि अस्माभिर्विलोकितानि। इदं तावत् अतीव प्रसिद्धं पद्यं मयरस तजभ क्षम्यताम् मयरस तजभनलग संमितं भ्रमति वाङ्मयं जगति यस्य स जयति पिङ्गलनागः शिवप्रसादाद् विशुद्धमतिः इति। तथा च गणानां बोधकम् इदं पद्यमपि अतीव प्रसिद्धम् आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् इति पद्यमपि अतीव इदं प्रसिद्धं वर्तते। एवञ्च यरताः यगणः रगणः तगणश्च आदिमध्यावसानेषु लाघवं यान्ति। एवञ्च यगणः आदौ लाघवं याति, तन्नाम आदौ लघुः ततो गुरुद्वयं भवति चेत् यगणः, न नाना इति भवति चेत् यगणः। तथा च मध्ये लघुत्वं भवति चेत् रगणः, नानना इति भवति चेत् अत्र दर्शितमेव वर्तते राजभा मन्यते धन्यता इत्यादिकं रगणः। तथा च अन्ते लघु भवति चेत् तगणः, नानान इति भवति चेत् वागीश देवेश इत्यादिकाः तगणाः भवन्ति। तथा च भजसा गौरवं यान्ति, आदौ मध्ये च अन्ते च क्रमेण गुरु मात्रा भवति चेत् तत्र तन्नाम अन्ये मात्रे लघु तत्र लघुभूते भवेतामित्यर्थः। एवञ्च भगणे तावत् आदौ गुरुत्वं तद् तदन्यत् लघुत्वं तदन्यद्वयं लघुत्वम् इत्यर्थः। तथा च भानस नानन इति भवति खलु, तत् भगणः इत्युच्यते। एवञ्च अत्रापि भवन्तः वारिज मानस मन्दिर इत्यादिकानि उदाहरणानि दृष्टानि। तथा च जगणे तावत् मध्ये गुरुत्वं भवति, जभान ननान गणेश इत्यादिकाः भवन्ति। अत्र विभाति विशेष इत्यादिकानि उदाहरणानि भवन्तो द्रष्टुमर्हन्ति। तथा च सगणः अन्ते गुरु भवति, ननना इति भवति चेत् वसुधा इति भवति चेत् अत्रापि भवन्तः उदाहरणानि द्रष्टुं शक्नुवन्ति। वसुधास् कागुहार नानन मध्ये लघु भवति चेत् रगणः, वरास आदौ लघुः भवति चेत् यगणः, धीश्री स्त्री मनौ तु गुरुलाघवम् इत्युक्तम्। यत् सर्वगुरुत्वे सति मगणः धीश्री स्त्रीम्, तथा च सर्वलघुत्वे सति नगणः नः सा न इत्यपि उक्तं वर्तते। एतेषु कश्चिदेकं किञ्चिदेकं सूत्रम् अस्माभिर्मनसि कर्तव्यं को गणः इति ज्ञानार्थम्। अन्यानि तावत् अन्यान्यपि ज्ञायन्ते चेत् वरम् अस्माकं व्यवहारदृष्ट्या एकं वयं मनसि कुर्मश्चेत् पर्याप्तम्। एते अंशाः प्रागुक्ताः। अधुना अस्माभिः अयमपि कश्चन भेदः मनसि कर्तव्यः यत् पद्यं चतुष्पदी तच्च वृत्तं जातिरिति द्विधा। तत्र पद्येषु द्वेधा अथवा वृत्तेषु द्वेधा वक्तुं शक्यते। यत् वृत्तम् इत्येकम् अपरं जातिः इति। पद्येषु द्वेधा वृत्तं जातिरिति।
एतदेव वयं वर्णवृत्तं मात्रावृत्तं चेत्यपि कथयामः। तत् उत्तरत्र ज्ञास्यते वर्णवृत्तमिति किमर्थं मात्रावृत्तमिति च किमर्थमिति। उदाहरणार्थं रथोद्धता, वंशस्थम्, इन्द्रवज्र, उपेन्द्रवज्र इत्यादिषु तत्र वर्णाः नियताः भवन्ति। यथा रथोद्धतायां पूर्वमपि यत्र यत्र लघुना रघुनाथ कीर्तनम् इत्युक्तम्, अथवा कौशिकेन सखि लक्षितीश्वरो, रथोद्धता वृत्ते प्रतिपादम् एकादशाक्षराणि भवन्ति। तत्र पुनः आदौ गुरुः तदूर्ध्वं लघुः इत्येव कश्चन नियतः वर्णविन्यासः भवति। तस्मादिदं वर्णवृत्तम् अथवा वृत्तम् इत्यपि कथ्यते। तदेव जातिः इति यत् कथ्यते अथवा मात्रावृत्तम् इति यत् कथ्यते, तत्र मात्राः प्रामुख्यं भजन्ते। उदाहरणमिदं वीक्षताम् यत् सत्वर कविता सविता, अत्र आर्यायां ओजपादयोः नाम प्रथम-तृतीयपादयोः आर्यायाम् अयं नियमः अस्ति यत् 12 मात्रा भवेयुः इत्यर्थः। 12 मात्राः भवेयुः। ताश्च 12 मात्राः मात्रा चतुष्टयस्य 3 गणाः भवेयुः इति। तदुत्तरत्र स्फुटं करिष्यामि। सद्यः अत्रैव वीक्षताम्। सत्वर कविता सविता इति। सत्वर गुरु लघु, आदौ गुरु ततो लघुद्वयम्, एवञ्च चतस्रो मात्राः। कविता लघुद्वयं गुरु च चतस्रो मात्राः। सविता लघुद्वयं गुरुश्च, एवं चतस्रो मात्राः। एवं संहत्य अत्र 12 मात्राः भवन्ति। सत्वर कविता सविता इत्यत्र 12 मात्राः भवन्ति। अयं नियमः यत् ओजपादयोः तन्नाम प्रथमे तृतीये च पादे 12 मात्राः भवेयुः। द्वितीय-चतुर्थयोः पादयोः कश्चिदन्यो नियमः वर्तते आर्यायां, तद्वयम् उत्तरत्र द्रक्ष्यामः। किञ्च एता 12 मात्राः षण्णां गुरूणां सन्निवेशेनापि भवितुमर्हन्ति। षण्णां गुरूणां सन्निवेशेन, यथा धीमान् धीमान् धीमानत्रा इति क्रियते चेत्, धीमानत्रा भाति इति क्रियते चेत्, भाति इति अन्ते उत्तरत्र यदि वयं गुरुं कुर्मः तन्नाम संयोगं कुर्मः चेत् इदं ति इत्यपि गुरुत्वं प्राप्नोति खलु। धीमानत्रा भाति इति कृतं चेत् षड्भिरेव अक्षरैः 12 मात्राः सम्पादिताः। तदेव अत्र वीक्षताम्। गणपतिरिति कविकुलपति, इदं किञ्चन स्वारसिकं यत् यदा वासिष्ठगणपतिमुनयः, ते काव्यकण्ठ इत्यपि नाम्ना अंकिताः, ते यदा नवद्वीपम् अगुः, तत्र कश्चन छन्दस्संवादः, पद्यमयः संवादः कश्चन कृतः। तत्र अम्बिकादत्तः इति कश्चन प्राज्ञः विद्वान् ज्येष्ठः आसीत्। सः आदौ आत्मानं तन्नाम अत्र अम्बिकादत्तः कः इति यदा गणपतिः वासिष्ठगणपतिमुनिः तरुणः आसीत्, मुनयः एते तरुणाः आसन्, ते तत्र अयं कः इति यदा अप्राक्षुः, तदानीं ते ज्येष्ठाः अम्बिकादत्ताख्याः ते कथयन्ति, सत्वर कविता सविता कश्चित् गौडोऽहम् अम्बिकादत्तः। तदुत्तररूपेण एते वासिष्ठगणपतिमुनयः गणपतिरिति कविकुलपतिरतिदक्षो दाक्षिणात्योऽहम् इति, एते दाक्षिणात्याः। तत् वङ्गदेशेषु काचित् गोष्ठी आसीत्, तत्र गतैरेतैः इदमुक्तमिति। तत्र गणपतिरिति अत्र वीक्षताम्, गणपतिरिति कवि कुलपति, एवञ्च 12 सर्वैरपि लघुभूतैरक्षरैः 12 मात्राः साधिताः। एतत्तु अस्माभिः मनसि कर्तव्यं यत् मात्रा चतुष्टये कश्चन तत्र विरामः भवेदिति। विरामो नाम यतन्न शब्दस्य समाप्तिरिति न, परन्तु इदं भवेत्, तन्नाम तत्र यथा भवतु तत् इतोपि पुनः काठिन्याय कल्पते। उत्तरत्र आर्यलक्षणं यदा पश्येम तदानीं ज्ञायते। एवञ्च अत्र एतत् मनसि भवतु यत् जातिः इति यदुच्यते अथवा मात्रावृत्तम् इति यदुच्यते, तत्र अक्षरनैयत्यं नास्ति, मात्रासम्पादनं मुख्यं भवति। वर्णवृत्तेषु अथवा वृत्तम् इति यदुच्यते तत्र
अक्षरनैयत्यं भवति। प्रतिपादम् एतावन्त्येव अक्षराणि भवेयुः। तत्र आनुपूर्वी अपि गुरुलघ्वानुपूर्वी अपि तद्वदेव भवेत् इति लक्षणान्यपि तदनुरोधेन तन्नाम घटेयम् इति कश्चन भेदः अनयोः, वर्णं जातिश्चेत्यनयोः। उत्तरत्र वयं तत् जानीयाम। अत्र कर्णाटात् बहवः सन्ति, यत् कर्णाटान्ध्रयोः तेटगीति इति वर्तते। पुनश्च कर्णाटभाषायां पञ्चमात्रा चौपदी, चतुर्मात्रा चौपदी, एवं षट्पद्यः अपि वर्तन्ते। ताः सर्वाः अपि जातिः इति अथवा मात्रावृत्तम् इति यः विभागः वर्तते तत्र अन्तर्भवन्ति। यथा पञ्चमात्रा चौपदी इत्युच्यते, तत्र ओजपादयोः यत् प्रथमे तृतीये च पादे प्रतिपादं विंशतिः मात्राः स्युः। ताश्च विंशतिः मात्राः पञ्चानां मात्राणां चतुर्भिः गणैः विभक्ताः स्युः, तावदेव वर्तते। ताः विंशतिः मात्राः कथमपि अस्माभिः साधयितुं शक्याः। तन्नाम परन्तु गुरुलघूनां कश्चन हृद्यसन्निवेशः तत्र सौन्दर्याय कल्पते, तद् मनसि कर्तव्यं भवतु। अधुना वयं साक्षात् प्रत्येकं वृत्तं पश्येम। अद्य वयं कतिपयानि विशिष्य अनुष्टुभिः किञ्चित् अधिकं इदं दृष्ट्वा तदनु वयं इन्द्रवज्र उपेन्द्रवज्र चेत्यादीन्यपि वृत्तानि किञ्चित् पश्येम। अत्र अनुष्टुप् इत्यस्य इदं किञ्चित् लक्षणं वर्तते, तत् लक्षणमहं कथयिष्यामि, परन्तु तदनु लक्षणविषये किञ्चित् अस्माभिर्द्रष्टव्यं वर्तते, तदपि उत्तरत्र कथयिष्यामि। छन्दोमञ्जर्याम् इदं प्रसिद्धं किञ्चन लक्षणं वर्तते, यत् पञ्चमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः गुरुषष्ठं च पादानां चतुर्णां स्यादनुष्टुभिः। पञ्चमं लघु सर्वत्र, चतुर्षु अपि पादेषु पञ्चमाक्षरं लघु भवेत्। अत्र इदं प्रथमं ज्ञेयम्, अनुष्टुप् इति तदैव उच्यते यदा आहत्य तस्मिन् पद्ये 32 अक्षराणि भवन्ति, 32 32 अक्षराणि भवन्ति चेत् अनुष्टुप् छन्दः। पुनः अनुष्टुप् छन्दसि केचन वृत्तभेदाः अपि उक्ताः, यथा तत्र विशेषाः अपि वर्तन्ते, यत् प्रमाणिका इति वर्तते, तथा च विद्युन्माला इत्यपि वर्तते। सर्वेपि गुरवः यदि भवन्ति विद्युन्माला इत्यपि वर्तते, तत् उत्तरत्र कथयिष्यामि, अग्रिमकक्षायां कथयिष्यामि। विशिष्य यत्र प्रतिपादम् 8 अक्षराणि भवन्ति तत् अनुष्टुप् छन्दः। तत्र प्रायेण प्रसिद्धानि यानि पद्यानि वर्तन्ते तानि एतत् प्रमाणिका अथवा विद्युन्माला इति यदुक्तं मया तेषु नान्तर्भवन्ति। अनुष्टुप् सामान्यम् इति वयं कथयामः। यथा वागर्थायुव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति वा भवतु। रामायणस्य बहुतमाः भागाः, महाभारतस्य बहुतमाः भागाः, एते सर्वेपि अनुष्टुभि वर्तन्ते। अत्यन्तं प्राचीनम् इदं वृत्तं, वैदिकवाङ्मयं समारभ्य अस्माभिः अनुष्टुप् छन्दः द्रष्टुं शक्यते। तथा च अस्य सामान्यं किञ्चित् लक्षणम् एवम् उक्तमस्ति यत् सर्वत्र सर्वेष्वपि पादेषु पञ्चमाक्षरं लघु भवेत्। पञ्चमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः, द्वितीयचतुर्थयोः पादयोः सप्तमाक्षरं लघु भवेत्। गुरुषष्ठं च पादानां चतुर्णामपि पादानां षष्ठं अक्षरं गुरु भवेत्। एतावदेव लक्षणम् अत्र उच्यते। अन्योपि कश्चन लक्षणपरः श्लोकः अस्ति, तत्रापि एतावन्त्येव लक्षणानि उक्तानि सन्ति। सर्वेषु पादेषु पञ्चमाक्षरं लघु भवेत्, द्वितीयचतुर्थयोः पादयोः सप्तमं लघु भवेत्, तथा च सर्वेषुपि पादेषु षष्ठः वर्णः गुरुः भवेत्। एवञ्च पञ्चमः लघुः, षष्ठः गुरुः इति सर्वेषु पादेषु समानः भागः। पञ्च द्वितीयचतुर्थयोः पादयोः सप्तमं लघु भवेत् इत्यपि कश्चन अंशः। परन्तु एतल्लक्षणम् अपूर्णम्, एतदस्माभिर्ज्ञातव्यम्। तर्हि कथम् अस्माभिरिदं लक्षणं ज्ञातव्यमिति चेत् पद्यानां दर्शनेनैव अस्माभिः अनुष्टुभः लक्षणं ज्ञातव्यं भवति। अतः
पुनश्च अनुष्टुप् किञ्चित् फ्लेक्सिबल् अस्ति तन्नाम यथा मया प्राक् दर्शितं रथोद्धतायाः उदाहरणम् अस्माभिः मनसि क्रियते चेत् यत्र यत्र गुरुः लघुः कौशिकेन गुरुः लघुः इत्येव क्रमः वर्तते परन्तु अनुष्टुभि तावत् किञ्चित् फ्लेक्सिबिलिटी अस्ति परन्तु तादृश सर्वेषु पादेषु आद्यानां चतुर्णाम् अक्षराणां नियमः नोक्तः अत्र वीक्षतां पञ्चमं लघु भवेत् षष्ठं गुरु भवेदिति सर्वेषु पादेषु नियमः उक्तः प्रथमानां चतुर्णां वर्णानां कः नियमः इति नास्ति द्वितीयचतुर्थयोः पादयोः सप्तमं लघु भवेदित्यपि उक्तं वर्तते तर्हि अस्तु तर्हि अन्येषु वयं यथेष्टं वक्तुं शक्नुमः तन्नाम आद्यानि चत्वारि अक्षराणि अहं गुरु लघुत्वेनैव प्रयुञ्जे किमिदं युज्यते तत्र किञ्चित् मया दर्शितं बहुमत कवीन्द्राणाम् 8 अक्षराणि सन्ति पञ्चमं लघु वर्तते बहुमत क इति पञ्चमं लघु वर्तते सप्तमं षष्ठं गुरुकृतमस्ति एवञ्च यल्लक्षणमुक्तं तद् घटते परन्तु बहुमत कवीन्द्राणाम् अनुष्टुभित्येव न भाति 8 अक्षराणि वर्तन्ते सरसवचसां चयः इति द्वितीयपादे पञ्चमं लघु कृतं षष्ठं एवं सारासाव च इति पञ्चमं लघु कृतं षष्ठं गुरु कृतं सप्तमं पुनः लघु भवेदिति द्वितीयपादे लघु भवेदित्युक्तं लघु कृतम् अष्टमं पुनः गुरु कृतं परन्तु अनुष्टुभिति न प्रतिभात्येव सरसवचसां चयः इति तर्हि अनुष्टुभि अस्माभिः प्रसिद्धानि यानि पद्यानि दृश्यन्ते तानि पद्यानि विलोक्य तद्गतिः काचित् अस्माभिः आत्मसात् कर्तव्या तत् सुवृत्ततिलके क्षेमेन्द्रः कथयति अत्र भवन्तः द्रष्टुं शक्नुवन्ति असंख्यो भेद संसर्गादनुष्टुप् छन्दसाङ्गणः तत्र लक्ष्यानुसारेण श्रव्यतायाः प्रधानता असंख्यो भेद संसर्गात् अनुष्टुप् छन्दसाङ्गणः तर्हि अनुष्टुभि आनुपूर्वी कीदृशी भवेदिति अस्माभिः यदि गण्यते तर्हि तत्र असंख्याः भेदाः दर्शयितुं शक्याः अतः भेद संसर्गात् अनुष्टुप् छन्दसाङ्गणः असंख्यः तत्र लक्ष्यानुसारेण श्रव्यतायाः प्रधानता तर्हि कुत्र श्रुतिसुभगत्वं श्रव्यता तन्नाम काचित् गतिः यदा हृद्या यदा भवति तदानीम् अस्तु इदम् अङ्गीकर्तुं शक्यम् यदि काचित् गतिः हृद्या न भवति यथा मया सरसवचसां चयः 8 वर्णाः वर्तन्ते उक्तानि लक्षणानि घटन्ते परन्तु वयं नाङ्गीकुर्मः अतः अनुष्टुप् छन्दसां भेदे कैश्चित् सामान्यलक्षणं यदुक्तं पञ्चमं कुर्यात् लघुषष्ठं तथा गुरु तत्राप्यनियमो दृष्टः प्रबन्धे महतामपि अत्र अयं कथयति क्षेमेन्द्रः सुवृत्ततिलकमिति क्षेमेन्द्रः अत्यन्तं प्रसिद्धः विशिष्टश्च नैकशास्त्रज्ञः स च काश्मीरेषु बभूव अवश्यं तद्विषये पठ्यतां स कथयति अनुष्टुप् छन्दसां भेदे कैश्चित् सामान्यलक्षणं यदुक्तं पञ्चमं कुर्यात् लघुषष्ठं तथा कुरु मया प्रागुक्तं खलु छन्दोमञ्जर्यादिषु विद्यमानं लक्षणं तत्राप्यनियमो दृष्टः प्रबन्धे महतामपि प्रबन्धे पञ्चमं लघु नियमेन कृतं न वर्तते तथापि दृष्टम् अस्ति तस्मादव्यभिचारेण श्रव्यतैव गरीयसी अत्र पुनः पुनः कथयति श्रव्यतायाः प्रधानता श्रव्यतैव गरीयसी इदं श्रव्यतैव गरीयसी इति अस्माभिः सर्वत्र मनसि कर्तव्यं लक्षणं घटते न वा इति न यथा वृत्तम् अथवा पद्यम् इति कदा अस्माभिः उपादेयं भवति यत्र गतिसुभगत्वं श्रुतिसुभगत्वं यत्र भवति तत् छन्दः अथवा तत्र पद्यत्वं घटते यदि श्रुतिसुभगत्वं नास्ति तत् केनचित् छन्दसा घटितं चेदपि लोकाः तत् नाद्रियन्ते अहम् उत्तरत्र कतिपयानि छन्दांसि अहं दर्शयामि यत्र छन्दो लक्षणं घटते परन्तु किञ्चन लक्षणमुक्तं किञ्चन छन्दः इति वक्तुं शक्यते परन्तु तत्र गतौ
हृद्यत्वं नास्ति तस्मात् अधिकैः कविभिः तानि छन्दांसि अधिकं नादृतानि तथा भूतान्यपि वर्तन्ते अहम् उत्तरत्र अहं दर्शयिष्यामि तर्हि श्रव्यतैव गरीयसी इत्येतत् अस्माभिः सर्वथा मनसि कर्तव्यम् अधुना वयम् अनुष्टुप् छन्दसः कतिपयानि लक्ष्यानि पश्यामः तत्र इदं मनसि कर्तव्यं यत् ओजपादयोः युग्मपादयोः कश्चन भेदः भवति यत् उदाहरणार्थम् आपादमौलिपर्यन्तम् इति यद्वर्तते इदं द्वितीयचतुर्थपादयोः इयं गतिः न घटते कुत्रापि तथा अस्ति वा नानान नान नानाना इति अन्तिमं त्रितयमपि गुरुत्वम् अन्तिमस्य त्रितयस्यापि यत् नानान पर्यन्तम् इत्यस्ति खलु अन्तिमत्रितयस्यापि गुरुत्वं युग्मपादेषु युग्मपादयोः न भवति एवं किल युग्मपादे पादयोः कथं भवति नाना ननन नानना प्रायेण तत्र सप्तमं अक्षरं लघ्वेव भवति सप्तमं द्विचतुर्थयोः इति यदस्ति तत् अवश्यं परिपाल्यते पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः इति यावत् पाल्यते तावत् वरं तत्राप्यनियमो दृष्टः इति विषयान्तरं यावत् पाल्यते तावत् अवश्यं पालनीयमित्येव अर्थः अन्येपि केचन विषयाः मनसि कर्तव्याः इत्येव अभिप्रायः ते तस्मिन् पद्ये यल्लक्षणम् उक्तं तत् हातव्यमिति न अन्येप्यंशाः मनसि कर्तव्याः इति तत्र अभिप्रायः तर्हि अस्माभिः एताः गतयः अस्माभिः वीक्षणीयाः यत् अत्र ओजपादयोः हृद्याः गतयः अथवा सुभगाः गतयः वीक्षन्तां यत् मया अत्र दर्शितमस्ति नानान नान नानाना इति कश्चन गतिविशेषः आपादमौलिपर्यन्तम् इदमपि बुद्धिर्बलयशोधैर्यं मा कर्म फलहेतुर्भूः अत्र हृद्यत्वं वर्तते तर्हि एतादृशम् इदमपि प्रायः विश्वं एतदत्र न घटते प्रायेण अत्र घटते विश्वं विष्णुर्व षट्कारो इति विश्वं विष्णुर्व षट्कारो इति विष्णुसहस्रनामस्तोत्रे प्रथमं वर्तते तत्र सर्वत्रापि अस्माभिः यत् हृद्याः गतयः कीदृश्यः वर्तन्ते इति मनसि कर्तव्यम् एवञ्च नाना न नान नाना इति पुनः एतदपि यो मां जयति संग्रामे नाना ननन नानान इदमपि सुन्दरम् तथा च वागर्था युव संपृक्तौ नानाना नननानान इत्यपि अथवा वार्धक्ये मुनिवृत्तीनां नानाना नननानान एवं नानानानानानान इत्यपि धर्मक्षेत्रे कुरुक्षेत्रे एवञ्च आसमुद्रक्षितीशानां नाननानाननानान सोहमा जन्मशुद्धानाम् एतेषां बहूनि लक्ष्याणि लक्ष्यं नाम प्रयोगाः दृश्यन्ते ननाना नननानान क्वसूर्यप्रभवो वंशः लघ्वादि बहु सुन्दरं भवति तितीर्षुर्दुस्तरं मोहात् एतत् तितीर्षुर्दुस्तरं मोहात् अत्रैव घटते ननाना नननानान प्रियवाक्यप्रदानेन सततानारताश्रान्त इति पुनः सदाशिवसमारम्भां ननाननननानान एतत् स्लैड्स् अपि अहं संविभजामि भवन्तः यथा समयम् एतत् सूक्ष्मम् अवलोकयन्तु तदा विभिन्नाः गतयः अस्माभिः ज्ञातुं शक्याः अत्र इदमपि अहं ज्ञापयितुम् इच्छामि गुरूणां लघूनां च संख्या यावत् तुल्या भवति तावत् वरं लघु आधिक्यं कदाचित् किञ्चिदिव असौन्दर्यं जनयति यथा इदं नाना धर्मक्षेत्रे कुरुक्षेत्रे एतत् बहुभिः गुरुभिः उपेतमिति किञ्चिदिव अहं दोषः इति न कथयामि किञ्चिदिव अहृदयं भवति परन्तु अत्र यदस्ति इदं सर्वात्मना अस्माभिः परिहर्तव्यं त्यक्तव्यम् इति अर्थः एते प्रयोगाः पूर्वैः कृताः परन्तु अस्मदीयेषु पद्येषु इयं गतिः अस्माभिः दूरीक्रियते चेत् वरं यत् अन्तिमाः त्रयः वर्णाः एतत् ओजपादयोः वर्तते
अन्तिमाः त्रयः वर्णाः पूर्वैः कैश्चित् बहु रेर् केसस् त्रयः अपि लघुरूपेण कृताः वर्तन्ते। यथा षड्जं मयूरो वदति, यतो यतो निश्चरति। अत्र भवन्तः इदमपि पश्यन्तु, पञ्चमः वर्णः गुरुः कृतः, यतो यतो निश्चरति। नभोऽन्तरिक्षं पञ्चमः गुरुकृतः, तदूर्ध्वं त्रयः वर्णाः लघुत्वं प्रापिताः, तत् हृद्यं न भवति। इदमपि चित्तं तु चेतो पञ्चमः गुरुः कृतः, तस्मात् गतिः न तावत् सुभगा भवति। षड्जं मयूरो वदति, यतो यतो निश्चरति, यतो यतो निश्चरति मनश्चञ्चलमस्थिरं। मनश्चञ्चलमस्थिरं तत् हृद्यं वर्तते, परन्तु यतो यतो निश्चरति तत् स्वारसिकं नास्ति। अतः तादृश्यः अहृदय्याः गतयः अस्माभिः परिहर्तव्याः। एताः युग्मपादे प्रशस्ताः गतयः। नाना नानन नानन वागर्थप्रतिपत्तये। पुनः नान नानान नानन कामितार्थप्रदायिने रत्नसंज्ञा विधीयते। मूढैः पाषाणखण्डेषु रत्नसंज्ञा विधीयते। नाना ननन नानन इदं बहु हृद्यं भवति। नासाभरणभासुरा नाननानन नानन नाननानन नानन किञ्चित् भेदः। निर्भयत्वमरोगत चन्दनन्नवने वने। नना ननन नानन नना ननन नानन क्वचाल्पविषया मतिः समुद्धरणपण्डिता। नना नानान नानन गुरूणामाकृतिं स्मरेत् षडेतामातरस्मृताः। नननाना नननानान नानन अथवा नननानान नानन क्षमया किन्न सिद्ध्यति स्वयमेवोपशाम्यति। ननना नननानन त्रिदिवत्त्रिदशालयाः त्रिदशा विबुधाः सुराः प्रविशन्ति मुखे मृगाः। एते तन्नाम यथा मया प्रागुक्तम्, एतानि पूर्वेषां पद्यानि अस्माभिः यदा विलोक्यन्ते तदा अस्माभिः अतः भवद्भिः अत्र Q&A मध्ये मया दृष्टं सदयं हृदयं यस्य इति ननना ननना नाना इत्यपि तत् सा सुन्दरी गतिः। आद्याः त्रयोऽपि वर्णाः यदा लघुत्वं प्रापिताः तदानीं तत् हृद्यत्वं न भजते, अस्माभिः मनसि कर्तव्यं। तर्हि अस्माकं कार्यं किमिति चेत् पूर्वेषां पद्यानि उच्चैः पठनीयानि अभ्यासार्थं। तदा गतिसुभगानि पद्यानि अस्माभिः द्रष्टव्यानि, उच्चैः पठनीयानि। पुनश्च अत्र अनुष्टुभिः सौकर्यम् अस्ति। यथा मया प्रागुक्तं प्रथमः गुरुः एव भवेत्, द्वितीयः लघुः एव भवेत् इति नास्ति इति हेतोः अस्माकं चिन्तनानि कथञ्चित् एड्जस्ट् कृत्वा अस्माभिः अनुष्टुभिः योजयितुं शक्यन्ते। इयं कक्षा विलम्बेन इति किमपि कर्तुं शक्यते। इयं कक्षा विलम्बेन प्रारब्धा इति किमपि तथा अस्माभिः चिन्तयितुं शक्यते। केवलम् अहम् उदाहरणरूपेण कथयन् अस्मि। भवन्तोऽपि सायङ्काले तु सम्प्राप्ते कार्याणां विरतिः सदा सायङ्काले तु सम्प्राप्ते इत्यादिकं किञ्चित् भवन्तः योजयितुं शक्नुवन्ति चेत् तत्र क्षेमेन्द्रः कथयति, तस्य कविकण्ठाभरणम् इति किञ्चित् वर्तते, तत्र खण्डशः अस्माभिः अभ्यासाः कर्तव्याः पद्यरचनादृष्ट्या, तथापि भवन्तः प्रयत्तुं शक्ष्यन्ति। पुनश्च अहम् अत्र कन्नडभाषिकाः सन्ति इति हेतोः कदाचित् मध्ये अहं कन्नडस्यापि उदाहरणानि कथयामि। अनुष्टुप् छन्दसि कन्नडपद्यान्यपि लिखितानि सन्ति। तत्र कडव शम्भुशर्मा इति कश्चित् आसीत्, तेन समग्रा भगवद्गीता अनुष्टुप् छन्दसा एव कर्णाटभाषया विलिखिता वर्तते। यत् यदा यदा हि धर्मस्य इति प्रसिद्धं पद्यं वर्तते खलु। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं तेन ಎಂದೆಂದಾದಪುದೋ ಪಾರ್ಥ ಸಲೆ ಧರ್ಮಕ್ಕೆ ಬಾಡಿಕೆ ಅಧರ್ಮಕ್ಕೇಳ್ಗೆ ಯಾದಾಗಳ್ ತನ್ನಂ ಪುಟ್ಟಿಸಿ ಕೊಂಬೆನಾಂ इति तेन कृतं वर्तते। धर्मक्षेत्रे कुरुक्षेत्रे इत्यस्य अरदिर्क्य कुरुक्षेत्रम्
अल्लिपोरल् के सेर्दपर् इति किमपि तेन कृतं बहु हृद्यम्। अतः अनुष्टुभिः कन्नडभाषयापि कर्तुं शक्यन्ते पद्यानि, भवन्तः मनसा धर्तुं शक्ष्यन्ति। अतः अस्माभिः सोऽहमाजन्मशुद्धानामाफलोदयकर्मणाम् आसमुद्रक्षितीशानामानाकरथवर्त्मनाम् यथा विधिहुताग्नीनां यथा कामार्चितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनां त्यागाय संहृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम् इत्येवं पूर्वेषां पद्यानि यदा अस्माभिः उच्चैः पठ्यन्ते तत्तद्गत्या तदा अस्माभिः सा गतिः अनुष्टुभः गतिः सर्वेषामपि वृत्तानाम् अहम् एतत् अत्र समूहे संविभजामि उच्चैः उच्चरितम् अपि वाय्स् क्लिप्स् अपि अहं प्रेषयिष्यामि येन भवन्तः स्वीये अनुकूले काले अभ्यासं कर्तुं शक्ष्यन्ति। इदं रामायणे विद्यमानं। तत्र सुन्दरकाण्डे हनुमान् यदा सीतां पश्यति सा सीता कथमासीदिति। इदं पद्यं तावत् एतत् पद्यस्तबकं भवन्तः ज्ञातुं शक्ष्यन्ति। यत् रघुवंशस्य उपोद्घातपद्यानि एतानि। रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। अत्र इदम् उपवासकृशान् दीनां निःश्वसन्तीं पुनः पुनः ददर्श शुक्लपक्षादौ चन्द्ररेखामिवामलां मन्दप्रख्यायमानेन रूपेण रुचिरप्रभां पिनद्धान् धूमजालेन शिखामिव विभावसोः पीतेनैकेन संवीतां क्लिष्टेनोत्तमवाससा सपङ्कामनलङ्कारां विपद्मामिव पद्मिनीम्। अनेन रूपेण यदि भवन्तः उच्चैः उच्चारयन्ति तदानीं तत् सौकर्याय कल्पते। गतिः अस्माकम् आत्मसात् कृता भवति इति मनसि कुर्वन्तु। अत्र इदमपि स्वारसिकं। ग्रहेणाङ्गारकेणेव पीडितामिव रोहिणीम् ओजपादयोः अन्ते ओजपादयोः अन्ते सहजः यदा लघुः भवति, सहज लघु नाम अत्र भवन्तः पश्यन्तु, अनुष्टुभः पठनकाले पूर्वार्धं पूर्णं यदा पठामः तदा तदुत्तमं। यथा उपवासकृशान् दीनान् निःश्वसन्तीं पुनः पुनः मिलित्वा पठनं वरं। पादानुरोधेन उपवासकृशान् दीनां निःश्वसन्तीं पुनः पुनः अभ्यासकाले पठ्यतां नाम यदि संस्कृतस्य उच्चारणम् अथवा तत्र प्रवेशकालः अस्ति इति। परन्तु अनुष्टुप् सर्वथा पूर्वार्धम् उत्तरार्धं च मिलित्वा पठ्यते, तदानीमेव सुन्दरम्। तदा अत्र भवन्तः पश्यन्तु, ओजपादयोः अन्ते लघुः वर्तते खलु। मन्दप्रख्यायमानेन रूपेण रुचिरप्रभाम्। यदि भवन्तः चतुरः पादान् पृथक् पृथक् यदि भवन्तः पठन्ति, मन्दप्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धां धूमजालेन इति दीर्घीकृत्य यदि पठन्ति तत् स्वारसिकं न भवति, हृद्यं न भवति। तथा कृपया मा कुर्वन्तु। मन्दप्रख्यायमानेन रूपेण रुचिरप्रभाम् पिनद्धां धूमजालेन शिखामिव विभावसोः तत् अत्यन्तं हृद्यं भवति। पुनः तेन अयं सहजलघुः यः वर्तते सः तथैव पठितः भवितुमर्हति। मन्दप्रख्यायमानेन रूपेण रुचिरप्रभां तत् तथैव वर्तते। सहजः लघुः यः वर्तते तथैव वर्तते। अत्र मया द्वित्राणि उदाहरणानि दर्शितानि। क्वचित् अर्थान्तरमपि गमयति। तापत्रयाग्निसन्तप्ता समाह्लादन चन्द्रिका इति पृथक् अस्माभिः तापत्रयाग्निसन्तप्ता समाह्लादन चन्द्रिका इति। अत्र तापत्रयाग्निसन्तप्त इत्यत्र पादः समाप्तः। सः लघुः वर्तते, तं भवन्तः दीर्घीकृत्य पठन्ति चेत् अर्थः एव अन्यः भवति। इदं ललितासहस्रनामस्तोत्रे वर्तते। अभिप्रायः कः? तापत्रयाग्निना ये संतप्ताः जनाः वर्तन्ते तेषां समाह्लादनार्थं चन्द्रिका इव एषा वर्तते। चन्द्रिका यथा अस्मान् आह्लादयति
तद्वत् तापत्रयाग्निना सन्तप्तान् जनान् एषा भगवती ललिता महात्रिपुरसुन्दरी आह्लादयति इति तथा अभिप्रायः। यदि भवन्तः तापत्रयाग्निसन्तप्ता इति कुर्वन्ति तर्हि सा स्वयमेव तापत्रयाग्निना सन्तप्ता इति भवति, विपरीतमर्थं जनयति। तद्वत् तत्रैव ललितासहस्रनामस्तोत्रे शिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा, तत्रापि शिञ्जानमणिमञ्जीरा इति क्रियते चेत् स्वारस्यं नश्यति। तथा अमरकोशेऽपि नभस्वद्वातपवन, अत्र किञ्चित् इदं कृतमस्ति, यथा मया ओजपादस्य अन्ते त्रयोऽपि लघवः कृताः, अतः गतिः किञ्चित् भग्ना, मिलित्वा पठनमेव सुन्दरं। नभस्वद्वातपवनपवमानप्रभञ्जनाः, पवमानप्रभञ्जनाः इत्यत्र गतिः सुन्दरी वर्तते, परन्तु एतत् पवन इत्यत्र गतिः किञ्चित् उपहता अस्ति। इदं बाणस्य काव्यं बहु सुन्दरं। नमस्तुङ्गशिरश्चुम्बिचन्द्रचामरचारवे त्रैलोक्यनगरारम्भमूलस्तम्भाय शम्भवे। चुम्बी इति न कर्तव्यम्, नमस्तुङ्गशिरश्चुम्बिचन्द्रचामरचारवे इति क्रियते चेत् तदानीं वरम्। अस्तु, एतावत् अनुष्टुभः विषयः एतावान्। भवन्तः यत्नं कुर्वन्तु, किञ्चित् पद्य तत्र पादस्य पादानां किञ्चित् रचनं तथा यत्नं कुर्वन्तु, तदानीं हृद्यं भवति। पद्यं हृद्यं विभावये इति किञ्चित् उत्तरार्धं भवति। इदम् उत्तरार्धं नाम द्वितीयचतुर्थयोः पादयोः पद्यं हृद्यं विभावये। न पद्यं कष्टकारणम् इत्यादिकं भवन्तः स्वयमेव यत्नं कुर्वन्तु। यथा मया प्रागुक्तं फ्लेक्सिबल् अस्ति, अतः अधिकं अस्माकं सौकर्याय कल्पते। अधुना वयम् अन्यानि पद्यानि गच्छेम। इदम् इन्द्रवज्र उपेन्द्रवज्र उपजातिश्चेति अत्यन्तं प्रसिद्धानि वृत्तानि। लघुगात्रेषु अनुष्टुभः अनन्तरं एतत् इन्द्रवज्र प्रसिद्ध्यति। तन्नाम इन्द्रवज्र उपेन्द्रवज्र तथा च उपजातिरपि प्रसिद्ध्यति। तस्य आदौ पद्यं पश्येम, यतः एतानि अस्माभिः क्वचित् विभिन्नानि स्तोत्राणि वा सन्ध्यावन्दनेषु वा पूजासु अस्माभिः यानि पद्यानि पठ्यन्ते तद्गतिमन्ति भवन्ति। तस्मात् पद्यानि आदौ पठन्तु। इदं कुमारसम्भवस्य पद्यं। क्रोधं प्रभो संहर संहरेति यावद्गिरः खे मरुताञ्चरन्ति तावत् सवह्निर्भवनेत्रजन्म भस्मावशेषं मदनञ्चकार इति इदं भवन्तः विभिन्नाभिः गतिभिः भवन्तः पठितुं शक्ष्यन्ति। क्रोधं प्रभो संहर संहर अथवा क्रोधं प्रभो संहर संहरेति यावद्गिरः खे मरुताञ्चरन्ति तावत् सवह्निर्भवनेत्रजन्म भस्मावशेषं मदनञ्चकार इति एवमपि पठितुं शक्यते। भवतु अत्र अन्यान्यपि कतिपयानि पद्यानि एतत् तुल्यानि भवन्तः स्मर्तुं शक्ष्यन्ति। यत् तदेव लग्नं सुदिनं तदेव, किञ्चित् भेदः वर्तते, कोऽयं भेदः इति उत्तरत्र वक्ष्याम्यहम्, परन्तु प्रायेण गतिः समाना। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि इत्यादिषु वयम् एतां गतिं वयं द्रष्टुं शक्नुमः। तर्हि लक्षणं किमिति चेत् लक्ष्यैः एव पद्यानां गतिं हृदिस्थं कुर्मः। लोकाभिरामं रणरङ्गधीरम्, एतदेव लोकाभिरामं रणरङ्गधीरम् इत्यादिकानि यानि वर्तन्ते। अथवा निर्मानमोहाजितसङ्गदोष इति गीतायामपि एतादृशानि पद्यानि वर्तन्ते। यदा उपजातिपर्यन्तं गच्छामः तदानीं इन्द्रवज्राका उपेन्द्रवज्राका उपजातिश्चका इति स्फुटम् अस्माभिर्ज्ञास्यते। अस्तु, इन्द्रवज्रायाः लक्षणमुच्यते। स्यादिन्द्रवज्र
यदि तौ जगौगः इति लक्षणम्। स्यादिन्द्रवज्रा यदि तौ जगौगः, तौ जगौगः इन्द्रवज्रा स्यात्। एतत् वृत्तरत्नाकरस्य इयं शैली अस्ति, यत् गणान् सः एवं निगदति यत् तौ इत्यस्ति खलु, तश्च तश्च तौ, एवञ्च द्वौ तगणौ इत्यर्थः। तगणस्य लक्षणं किं? ताराज नानान इति तस्य लक्षणं। यरता यान्ति लाघवम् इत्यपि मनसि क्रियताम्। नानान इति तगणः, तगणद्वयं नानान नानान इति भवतु। तदनु जगणः ननान जभान गणेश जगणः। ततः जगौ जश्च गश्च जगौ पुनः गः गुरुः। एवञ्च तगणद्वयं जगणः, अत्र गौ इत्यत्र एकः गकारः पुनश्च गकारः, एवञ्च गुरुद्वयम् इत्यर्थः। एवं तगण तगण जगणाः तदनु गुरुद्वयं भवति चेत् इन्द्रवज्रा इति। एतत् प्रस्तारादिकं विलिख्य पद्यरचना इति अभ्यासं मा कुर्वन्तु, केवलं गतिं हृदि कुर्वन्तु। क्रोधं प्रभो संहर संहरेति नाना न नाना न नाना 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 न नाना न नाना न नाना नाना इत्यपि भवन्तः मनसि कर्तुं शक्नुवन्ति। यावद् गिरः खे मरुताञ्चरन्ति तथा गतिं मनसि कर्तुं शक्ष्यन्ति। अहम् अग्रिममपि अहं लक्षणं कथयामि, अनन्तरं भवन्तः। एतत् कुमारसम्भवे बहु सुन्दरं पद्यं। यदा शिवः तृतीयं नेत्रम् उद्घाटयति, सः एतत् कुतः एवं मां को वा मां बाधते इति, तृतीयं नेत्रं साक्षात् यदा उद्घाटयति कुपितः भवति, तदानीं क्रोधं प्रभो संहर संहर इति यावत् खे आकाशे मरुतां गिरः, मरुतः देवताः, एवञ्च मरुतां गिरः चरन्ति, यदा यावत् देवतानां गिरः आगताः तावत् सः वह्निः, सः अग्निः, कीदृशः अग्निः? भवनेत्रजन्म, भवः शिवः, तस्य तृतीयनेत्रात् उत्पन्नः अग्निः भस्मावशेषं मदनं चकार। मदनं भस्मावशेषं चकार, मन्मथः भस्मावशेषः सञ्जातः इति तत्र भवन्तः द्रष्टुं शक्ष्यन्ति। हे प्रभो, क्रोधं संहर संहर इति आकाशे तत्र देवताभिरेव स्मरः मदनः प्रेषितः खलु शिवतपोभङ्गार्थम्। इदानीं सः मन्मथः कथञ्चित् शिवस्य तपः भञ्जयति, तस्य एकाग्रतां नाशयति इति तेषां विश्वासः आसीत्। परन्तु इदानीं सः स्वयं भग्नः भवति इति, अथवा भस्मीभूतः भवति इति धिया देवताः संहर संहर इति अत्यन्तं त्वरितगत्या कथयन्तः सन्ति। ते अंशाः अत्र स्वारसिकाः। पद्यमपि एतत् सर्वात्मना इन्द्रवज्रावृत्तस्य लक्षणानि अनुसरति। अस्तु, अधुना उपेन्द्रवज्रावृत्तं प्रति गच्छेम। उपेन्द्रवज्रायाः इन्द्रवज्रायाश्च भवन्तः लक्षणं पश्यन्तु, अथवा पद्यमेव पश्यन्तु भवन्तः। व्रतायतेनानुचरेण धेनोर्न्यषेधिशेषोऽप्यनुयायि वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः इति उपेन्द्रवज्र लक्षणघटितं पद्यम्। तर्हि गतिः कथं भवति? व्रतायतेनानुचरेण धेनोः ननाननानाननाननाना। अयो, प्रागुक्तम् एतच्च समानमेव श्रूयते खलु इति चेत् केवलम् एतावानेव भेदः अत्र भवन्तः द्रष्टुं शक्ष्यन्ति। यत् आद्यं गुरुम्, इन्द्रवज्रायां यः आद्यः गुरुः, तं भवन्तः लघुत्वेन परिणामयन्ति चेत् उपेन्द्रवज्रा प्राप्ता। अत्र नाना न नाना न नाना नाना आसीत् खलु, अत्र नना न नाना न नाना नाना इत्यस्ति, तावदेव भेदः। भवन्तः व्रताय इत्येतदस्ति खलु, त्रेतायतेनानुचरेण धेनोः इति कुर्वन्ति चेत् इदमेव अभवत्, इन्द्रवज्रावृत्तमेव अभवत्। अतः अयमेव एतावानेव कश्चन भेदः, यत् इन्द्रवज्रायाः यः आदौ गुरुः वर्तते, लघुत्वेन सम्पाद्यते चेत् उपेन्द्रवज्रा भवति।
व्रतायतेनानुचरेण धेनोर्न्यषेधिशेषोऽप्यनुयायि वर्गः न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः। रघुवंशे द्वितीयसर्गे विद्यमानम् इदं पद्यम्। अत्र अयं रघुः नन्दिन्याः परिचरणार्थं यत् प्रतिष्ठते तदा सः किं करोति? व्रतायतेनानुचरेण धेनोः, सः व्रताय धेनुम् अनुसरति। तस्मात् अवशिष्टः, यद्यपि वसिष्ठाश्रमं प्रति स जगाम, यत् सः अगच्छत्, यत् सः गतवान्, तदानीम् अत्यन्तम् अल्पैरेव अनुयायिभिः सः तत्र गतवान् आसीत्। पुनश्च यदा नन्दिन्याः अनुसरणार्थं सः यदा प्रस्थितः वसिष्ठस्य उपदेशानुसारेण, तदा सः यः अत्यल्पः अनुयायिवर्गः आसीत्, तन्नाम न्यूनसङ्ख्याकः यः अनुयायिवर्गः आसीत्, सोऽपि न्यषेधि, निषिद्धः। मास्तु, अहम् एकाकी गच्छामि, अहम् एकाकी एव नन्दिनीम् अनुसरामि इति सः प्रस्थितः। किमर्थं? तस्य रक्षणा नावश्यकी, सः राजा वर्तते खलु, तस्य रक्षणं नावश्यकम् इति जिज्ञासायां कविः कालिदासः कथयति, न चान्यतस्तस्य शरीररक्षा स्ववीर्यगुप्ता हि मनोः प्रसूतिः। तस्य राज्ञः दिलीपस्य अन्यतः शरीररक्षा न। अयं दिलीपः नन्दिनीम् अनुसर्तुं प्रतिष्ठते, तथा च उपचरणार्थं प्रतिष्ठते। अनुयायिवर्गः किमर्थं? रक्षणार्थं। किमर्थं दिलीपस्य रक्षणार्थम् अनुयायिवर्गः? रघोः मनोः प्रसूतिः, यत् मनुवंशे ये उत्पन्नाः वर्तन्ते ते सर्वेपि स्ववीर्यगुप्ताः, स्वीयपराक्रमेणैव आत्मानं रक्षितुं समर्थाः, पुनः अन्ये नावश्यकाः इति बहु सुन्दरम् इदं पद्यं। केवलं स्वारस्यार्थम् अत्र मध्ये किञ्चित् पद्यानाम् अर्थमपि कथयन्नस्मि। एवञ्च अयं कश्चन भेदः अनयोः। उभयोः लक्षणं यदि मिश्रितं भवति तर्हि उपजातिः इति वृत्तम्। अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः, ताः उपजातयः इति बहुवचनं प्रयुक्तम्। उपजातेः बहवः भेदाः उच्यन्ते, तदहम् उत्तरत्र वक्ष्यामि। अनन्तरोदीरितलक्ष्मभाजौ, लक्ष्मशब्दस्य लक्षणम् इत्यर्थः। एवञ्च अनन्तरं, तन्नाम अन्तरेण विना यत् पूर्वं लक्षणद्वयं कथितम्, इन्द्रवज्रायाः उपेन्द्रवज्रायाः यत् लक्षणद्वयं कथितं, तल्लक्षणोपेतौ पादौ यदि भवतः, यदीयौ पादौ, तन्नाम उभाभ्यामपि इन्द्रवज्र उपेन्द्रवज्रयोः यत् लक्षणं कथितं, तदुभयमिश्रिताः पादाः यदि भवन्ति तर्हि यदीयौ पादौ भवतः ताः उपजातयः। एताः उपजातयः बहुप्रकारकाः, तस्मात् हेतोः उपजातयः इति इदं बहुवचनं प्रयुक्तम्। अत्र भवन्तः कतिपयानि पद्यानि भवन्तः द्रष्टुं शक्ष्यन्ति। सञ्चारिणी दीपशिखेव रात्रौ यय्यं व्यतीयाय पतिं वरासा, नरेन्द्र मार्गाट्ट इव प्रपेदे विवरणभावं ससभूमिपालः। अर्थमहम् उत्तरत्र कथयिष्यामि, केवलं भवन्तः कौण्ट् कुर्वन्तु अथवा गतिमेव हृदि कुर्वन्तु। अत्र पश्यन्तु, सञ्चारिणी 11 अक्षराणि, गतिः कथञ्चित् इन्द्रवज्रायाः वा उपेन्द्रवज्रायाः वा, नाना न नाना न नाना नाना। प्रथमः गुरुः वर्तते, तर्हि इन्द्रवज्रावृत्तम्। अत्रापि यय्यं व्यतीयाय पतिं वरासा, इन्द्रवज्रावृत्तम्। नरेन्द्र मार्गाट्ट इव प्रपेदे, न इति लघुः आदौ कृतः वर्तते, तस्मात् उपेन्द्रवज्रावृत्तं सम्पन्नम्। नरेन्द्र मार्गाट्ट इव प्रपेदे विवरणभावं ससभूमिपालः, पुनः लघ्वादिकृतं वर्तते, तर्हि उपेन्द्रवज्रावृत्तम्। अत्र उपेन्द्रवज्रायाः लक्षणम् अपेक्षितं चेत् पश्यन्तु। उपेन्द्रवज्राजतजास्ततोगौ जगणः तगणः जगणः गुरुः गुरुः, एतत् तदेव तगणः जगणः गुरुः गुरुः। आद्यः वर्णः परिवृत्तः इति गणोऽपि परिवृत्तः, तत्र तगणः इति उक्तः आसीत्, तत्र जगणः इति भवति। उपेन्द्रवज्राजतजाः ततः गौ, ततः गुरुद्वयम्, जगण तगण जगणाः ततः गुरुद्वयम्।
तत् उपेन्द्रवज्रालक्षणम् उत्तरार्धे घटते। एवञ्च पूर्वार्धे प्रथमे द्वितीये च पादे इन्द्रवज्रालक्षणं, तृतीये चतुर्थे च पादे उपेन्द्रवज्रालक्षणम्, अतः उपजातिः। इदं वीक्षताम्। तुषारलेखाकुलितोत्पलाभे पर्यश्रुणी मङ्गलभङ्गभीरुः अगूढभावापि विलोकने सा न लोचने मीलयितुं विशेः। अत्र तुषारलेखा उपेन्द्रवज्र, पर्यश्रुणी इन्द्रवज्र, अगूढभावापि उपेन्द्रवज्र, नलोचने उपेन्द्रवज्र, एवञ्च त्रयः पादाः उपेन्द्रवज्राघटिताः, एकः पादः इन्द्रवज्रालक्षणम् अनुसरति। एवञ्च एकत्रापि यदि वृत्तान्तरस्य लक्षणं यदि तत्र अन्वेति तर्हि उपजातिरित्येव अस्माभिः। एवं नास्ति यत् पादद्वयम् इन्द्रवज्रोपेतं पादद्वयम् उपेन्द्रवज्रोपेतं तर्ह्येव उपजातिरिति वक्तव्यमिति नास्ति। एकोऽपि पादः यदि अन्यल्लक्षणं प्राप्नोति तर्हि उपजातिरित्येव कुक्षिं प्रविशति। तदेव अत्र भवन्तः पश्यन्तु। क्रोधं प्रभो संहर संहरेति यावद्गिरः खे मरुताञ्चरन्ति तावत् स वह्निर्भवनेत्र जन्म भस्मावशेषं मदनञ्चकार। सर्वमपि इन्द्रवज्रालक्षणघटितमेव वर्तते। व्रतायतेनानुचरेण धेनोर्न्यषेधि न चान्यतस्तस्य स्ववीर्यगुप्ता लघ्वादिकमेव वर्तते, अतः उपेन्द्रवज्रालक्षणं वर्तते। एवञ्च त्वमेव माता च पिता त्वमेव, अतः तत्र सर्वात्मना उपेन्द्रवज्रलक्षणं घटते। परन्तु अत्र यानि लक्षणानि यानि पद्यानि वर्तन्ते भवन्तः इदं प्रसिद्धमेव गीतायाः 15 निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत्। इदं सर्वात्मना इन्द्रवज्राम् अनुसरति। निर्मानमोह निर् इति गुरुत्वम्, अध्यात्मनित्या इति गुरुत्वम्, द्वन्द्वैर्विमुक्ता गुरुत्वम्, गच्छन्त्यमूढाः। एवञ्च इदं पद्यं वस्तुतः इन्द्रवज्रायामेव घटते। मया अत्र उपजातौ योजितं, तत् परिष्करित्वा अहं प्रेषयिष्यामि। तथा च इदं वीक्षतां नीतिशतकस्य पद्यं। येषान्न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति। अत्र त्रयः पादाः इन्द्रवज्रालक्षण लक्षणोपेताः। येषान् गुरुवादी एव वर्तते। ज्ञानं न शीलं न गुरुवादी, ते मर्त्यलोके गुरुवादी, परन्तु मनुष्यरूपेण इत्यत्र लघ्वादिकृतम् अस्ति, अतः उपेन्द्रवज्रा भवत्। अस्माभिः उपजातिरित्येव कथ्यते। अस्तु, अत्र आदौ यदि भवताम् अत्र यतिनियमः इति कोऽपि नास्ति, तथापि एतत् 5-6 इत्येतत् किञ्चित् सुन्दरं भवति। लोकाभिरामं रणरङ्गधीरं निष्कम्पवृक्षं निभृतद्विरेफम् अस्त्युत्तरस्यां दिशि देवतात्मा। एतत् सर्वं भवन्तः मनसि कुर्वन्ति चेत् तथा तद्वत् पद्यानि भवन्तः रचयितुं शक्ष्यन्ति। पद्यं मनोज्ञं तथा पद्यं मनोज्ञं भवति प्रसादात् इति प्रसादः गुणः। एवं लोकाः समस्ताः सुखिनो भवन्तु इति। एते सर्वेपि अस्माभिः मनसि कर्तुं शक्यः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्याय्येन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। इन्द्रवज्रा एव वर्तते। किञ्चित् इदम् अनन्तरत्न लघ्वादि क्रियते चेत् सुन्दरम्। एते गणेशवर्याः शताधायिनः ते एतानि छन्दांसि बहुधा मीमांसन्ते। अत्र इदं वीक्षताम्। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। हिमालयो तत् पर्वतः खलु आरोहणं, तस्मात् लघ्वादि कृत्वा तदूर्ध्वं गुरु निवेश्यते चेत् तदानीं हिमालयो नाम तत् सुन्दरम् इति। अतः उपजातौ अपि
अयं क्षेमेन्द्रः कथयति यत् लघ्वादि तन्नाम उपेन्द्रवज्र आदौ निविश्यते चेत् वरमिति क्षेमेन्द्रः कथयति। अनन्तरत्नप्रभवस्य यस्य हिमन्न सौभाग्यविलोपि जातम् इति तथा क्रियते चेत् वरम् इति स कथयति। उत्तरत्र वयं पुनः पश्येम। इदं रामायणस्य सीतां दृष्ट्वा नाम सीता इति भ्रमेण हनुमान् किं कृतवान् इति तत्र रावणस्य अन्तःपुरे आस्फोटयामास चुचुम्बपुच्छन्ननन्दचिक्रीडजगौ जगाम स्तम्भानरोहन् निपपात भूमौ निदर्शयन् स्वां प्रकृतिं कपीनाम् एतत् वाल्मीकिरामायणे वर्तते। आस्फोटयामास पुच्छं चुचुम्ब, अयं वानरः खलु कपिः, सः पुच्छं चुचुम्ब। किमर्थं? सीता मया दृष्टा प्राप्ता इति आनन्देन। यद्यपि भ्रमः सः यत् सा सीता नासीत्। चुचुम्ब पुच्छं ननन्द, सः नन्दितवान्, हृष्टः। चिक्रीड, तत्रैव क्रीडितुम् आरब्धवान्। जगौ, गीतवान्। जगाम, इतस्ततः गतवान्। स्तम्भान् अरोहत्, स्तम्भान् तत्र आरूढवान्, पुनः आरुह्य भूमौ निपपात। कपीनां चेष्टाः पश्यन्तु भवन्तः, एतत् बहु सुन्दरं वर्तते। निदर्शयन् स्वां प्रकृतिं कपीनाम् आनन्दस्य अतिशयेन सः किं किं न कृतवान् इति वाल्मीकिमुनिः दर्शयति। अत्रापि पश्यन्तु, आस्फोटयामास चुचुम्बपुच्छम् इन्द्रवज्र, ननन्दचिक्रीड उपेन्द्रवज्र, स्तम्भानरोहत् इन्द्रवज्र, निदर्शयन् उपेन्द्रवज्र। एवञ्च इदम् उपजातिरिति अस्माभिः ग्राह्यम्। एतदपि अस्माभिः द्रष्टव्यं यत् उपजात्या निबद्धानि पद्यान्यधिकानि, यतः तत्र किञ्चित् स्वातन्त्र्यं प्राप्यते, अत्यन्तम् अस्माभिः लीलया विहर्तुं शक्यम्। अतः कालिदासस्य बहुषु सर्गेषु उपजातिः अस्माभिर्द्रष्टुं शक्यते। अथ प्रजानामधिपः प्रभाते इति द्वितीयं सर्गम् आरभते। तमध्वरे विश्वजितिक्षितीशं निःशेष विश्राणितकोशजातम् इति पञ्चमं सर्गम् आरभते। सतत्र मञ्चेषु मनोज्ञवेशान् इति पुनः सर्गान्तरम् आरभते। उपजात्या बहुधा स निबध्नाति। इन्द्रवज्र उपेन्द्रवज्र मध्ये क्वचित् एवं द्रष्टुं शक्यते, यथा मया दर्शितं क्रोधं प्रभो संहर संहरेति इति, तथा मध्ये क्वचित् दृश्यते, तावदेव। एतत् वयम् उत्तरत्र पश्येम यत् क्वचित् यदा यमकं वा प्रासार्थं वा किमपि सर्वेपि पादाः समानलक्षणोपेताः एव यदा आवश्यकाः, तदानीम् उपेन्द्रवज्रा एव कैश्चित् तत्तत् प्रसङ्गे आश्रिताः वर्तन्ते। उपेन्द्रवज्र आश्रिता अस्ति, इन्द्रवज्रा तु मया दर्शिता, परन्तु उपजातिरेव अधिकं प्रसीदति, तस्मात् उपजातिरेव अधिकम् आश्रिता वर्तते पूर्वकविभिः। भवतु, एतावता अद्यतनं वयम् उपसंहरेम।